अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्नः पाण्ड्यखण्डाधिराजः त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायामग्नधीरालुलोके नैवागस्त्यं प्राप्तमातिथ्यकामम्। कुम्भोद्भूतिस्तम्भृतः क्रोधभारः स्तब्धात्मा त्वं हस्तिभूयं भजेति शप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वस्मृतिव्यक्तिधन्यं दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैलेयोदपोयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तस्तरस्यां यूथैस्तार्थन् त्वत्प्रणुन्नोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानाम् त्वत्सेवाया वैभवादुर्निरोधं युध्यन्तन्तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्तन् हस्तिवर्यौ व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डोत्क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तन्निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं स्तोन्वगादीत् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाहमित्यप्रयाति सर्वात्मा त्वं भूरि कारुण्यवेगात् तार्क्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रन्तं हस्तपद्मेन धृत्वा चक्रेण त्वं नक्रवर्यौ व्यदारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ती त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतद्वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्त्वैनन्तेन सार्धं गतस्त्वं जिष्ण्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षड्विंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकम् क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यां शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवतां च जानाम् शापेन प्रथितजरेऽथ निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरन्तदानीं प्रादुष्यन् वरदपुरः परेण धाम्ना हे देवादिति च कुलैर्विधाय सन्धिं पीयूषं परिमथतेति पर्यशास्त्वम् सन्धानं कृतवति दानवैस्तुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वौ विनिहितवान् पयः पयोधौ
आधाय द्रुतमथवा सुकिंवरत्रां पाथोदौ विनिहित सर्वबीजजाले प्रारब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोत्सुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषीः कमठतनुं कठोरपृष्ठाम् वज्रातिस्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोदेः कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथमुन्निनेथ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुर्दृढर्मिह सम्मदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्दामभ्रमणजवोन्नमद्गिरीन्द्रन्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादयः प्रमोदात् उद्भ्रान्तानुनुवुरुपात्त पुष्पवर्षाः दैत्योघे भुजगं मुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकार्ये एकस्त्वङ्करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टाविंशतितमं दशकम् अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलन्तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थम् विमथत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यधास्त्रिधामन् हयरत्नमभूदते थे भरत्नम् युतरुश्चाप्सरसुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलोऽपि स्पृहयां बभूव लोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारीत् सकलोपहृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपातिमुग्धत्पदपाङ्गैरवभूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारा प्रमुखैस्ताममराधयोन्वभूषन् वर्णस्रजमात्तभृङ्गनादां दधती सा कुचकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावम्
भुवनानाञ्जननीमनन्यभावां स्वदुरो विलसत्तदीक्षण श्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहन विभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवी मदास्त्वमेनाम् अतिसम्माननया महासुरेभ्यः तरुणाम्बुधसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलसे वहन् कराभ्याम् अखिलार्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटाद्युत्पत्तिवर्णनम् लक्ष्मी स्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति अष्टाविंशतितमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ एकोनत्रिंशत्तमं दशकम् देवानाम् अमृतोपलब्धिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयोध्य कलहादिति च बभूवुः श्यामां रुचापि वयसापि तनुन्तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुत्स्वदुरोजकुम्भे का त्वं मृगाक्षि विभजस्व सुधामिमामि क्यारूढरागविवशानभियाचतो मून् विश्वस्य ते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः मोदात् सुधा कलशमेषु ददत्सु सात्वं दुश्चेष्टितं मम सहध्वमिति ब्रुवाणा पङ्क्तिप्रभेद विनिवेशित देवदैत्याः लीलाविलासगतिभिः समदास्तु धान्ताम् अस्मात् स्वीयं प्रणयिनीत्य सुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधव्यलाभीः त्वत्तस्तुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेऽथ मूर्च्छतिरणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमिमथमालिमुखाञ्जगन्थ शक्रो जघान बलिजम्भवलान् सपाकान् शुष्कार्द्रदुष्करवधेन मुचौ चलूने फेनेन नारदगिरान्यरुणोरणं त्वम् योषावपुर्दनुजमोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् महेशः भूतैस्तमङ्गिरिजया च गतः पदन्ति स्तुत्वा ब्रवीदभिमतन् त्वमथोतिरोधाः आरामसीमनि च कन्दुकघातलीलालोलायमाननयनाङ्कमनीं मनोज्ञाम् त्वामेष वीक्ष्य विगलद्वसनां मनो भूवेगादनङ्गरिपुरङ्ग समालिलिङ्ग भूयोऽपि विद्रुतवतीमुपधाव्य देवः वीर्यप्रमोक्षविकसत्परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्ववमा तत्तादृशस्त्वमवपात निकेतनाथ इति श्रीमन्नारायणीये देवानाम् अमृतोपलब्धिप्रकारवर्णनं नाम
एकोनत्रिंशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रिंशत्तमं दशकं वामनावतारवर्णनम्। शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुः क्रतुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान्त्रिलोकीं चक्रे वशे स तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाददितिर्विषण्णा संकाश्यपन्निजपतिं शरणं प्रपन्ना त्वत्पूजनन्तदिदुतं त्वत्पूजनन्तदिदुतं तत्त्वत्पूजनन्तदुदितं हि पयोव्रताख्यं सा द्वादशाहमचरत्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्या श्यामश्चतुर्भुजवपुः स्वयमाविरासीः नम्राञ्चतामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निदधत्तदानीं प्राप्तोऽसि गर्भमदितेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णव दिव्यरूपं सा द्वादशी श्रवणपुण्यदिने भवन्तम् पुण्याश्रमन्तमभिवर्षिति पुष्पवर्षैः हर्षाकुले सुरकुले कृततुर्यघोषे बद्ध्वाञ्जलिं जय जयेति नुतः पितृभ्यां तन्तक्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षवलयादिभिरक्ष्यमाणः देदीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधम् गात्रेण भावि महिमोचित गौरवं प्राक् व्यावृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विव सन्निधातुम् तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वैरुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनुतनत्कुमारः योगीनुकोऽयमिति शुक्रमुखैश्शशाङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृती परिणिज्य पादौ तत्तोयमन्वधृतमूर्धनि तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुतदिदन्दिति चोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वं विभो गुरुपुरालय पालयेथाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकत्रिंशत्तमं दशकं बलिदर्पहरणवर्णनम् प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नचितरचयन्नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितो विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्यकारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयीपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यन्न वा स्यात्
विश्वेशं मां त्रिपदमिह कियाचसे बालिशस्त्वं सर्वां भूमिवृणु किममुनेत्यालपत्वां सदृप्यन् यस्माद्दर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवति दातु कामेऽथ तोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तम् मामादेयं हरिरयमिति व्यक्तमेव बभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहम् दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यम् चित्रं चित्रं सकलमपि स प्रार्पयत्तोय पूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्ऋषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृदधवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रन्निजपदगतं पुण्डरीकोद्भवोऽसौ पुण्डीतो यैरसि च दपुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्दैत्यास्त्वनुमतिनृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्गता भङ्गमापन् कालात्मायौ वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेऽथ पातालमापुः पाशैर्बद्धं पदगपतिना दैत्यमुच्चैरवादीः तार्तीयेकं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन्नित्यकम्पौ वदन्तं प्रह्लादस्तं स्वयमपगतो मानयन्नस्त्ववित्वाम् दर्पोच्छित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णावलिं तं विप्रैः सन्तानितमखबरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्पहरणवर्णनं नाम एकत्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ द्वात्रिंशत्तमं दशकं मत्स्यावतारवर्णनम्। पुरा हयग्रीवमहासुरेण षष्ठान्तरान्त्योद्यतकाण्डकल्पे निद्रोन्मुखब्रह्ममुखादृतेषु वेदेष्वधित्सः किल मत्स्यरूपम् सत्यव्रतस्य द्रमिलादिभर्तृः नदीजले तर्पयतस्तदानीं सत्यव्रतस्य द्रमिलाधिभर्तुः नदीजले तर्पयतस्तदानीं कराञ्जलौ सञ्ज्वलिता कृता कृतिस्त्वम् अदृश्यताः कश्चन बालमीनः क्षिप्तं जले त्वां चकितौ विलोक्य निन्येऽम्बुपात्रेण मुनिस्वगेहम् स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानशिषे विभो त्वं योगप्रभावाद् भवदग्नयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः
प्राप्ते त्वदुक्ते अनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिण्युद्घूर्णमानः शरणय्ययौ त्वाम् धरान् त्वदादेशत्करीमवाप्तां नौरूपिणीमारुरुहुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयः त्वमम्बुधेराविरभूर्महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वत्तुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परञ्चोपदिशन्नचारीः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तम् वैवस्वताख्यं मनुमादधानः क्रोधाद्धयग्रीवमभिकृतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन् निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम द्वात्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।